नमो नमः। मे मासस्य बालभारतीपत्रिकायां सर्वेषां हार्दं स्वागतम्। अद्यतनविषयः अस्ति विज्ञानप्रयोगः। प्रयोगार्थम् आवश्यकसामग्री कः? श्वेतपत्रं, वर्णलेखनी, काचचषकः तथा जलम्। एषः प्रयोगः, प्रयोगस्य नाम अस्ति प्रकाशस्य अपवर्तनम्। वयं सर्वे जानीमः यत् प्रकाशः सरलरेखायां गच्छन् प्रतीयते, किन्तु यदा एषः प्रकाशः एकस्मात् पारदर्शिमाध्यमात् अपरस्मिन् पारदर्शिमाध्यमे प्रविशति तदा किं भवति? तदापि सरलरेखायाम् एव प्रविशति अथवा न? आगच्छन्तु पश्यामः। आदौ अहं किं करोमि? श्वेतपत्रे अहं द्वौ शरौ आलिखामि। उभौ अपि शरौ समानदिशायाम् एव चलतः। अनन्तरम् अहम् एतं काचचषकम् अत्र स्थापयामि। अधुना पश्यतु किं दृश्यते? उभौ अपि शरौ समानदिशायाम् एव चलतः, यथा पूर्वम् एव समानदिशायां चलतः। कोऽपि परिवर्तनं नास्ति। अधुना अहं किं करोमि? काचचषकं जलेन पूरयामि। अधुना पश्यतु किं दृश्यते? अधस्तनशरस्य दिशापरिवर्तनं भवति। सत्यम्? एतस्य कारणं किं? कारणम् एतत् अस्ति, प्रकाशः आदौ काचमाध्यमेन अनन्तरं जलमाध्यमेन प्रविशति। अतः प्रकाशः किञ्चित् तिर्यक् भूत्वा प्रविशति। तस्य प्रवासः सरलरेखायां नैव भवति। एतदेव कारणमस्ति यत् वयं सर्वे अधस्तनशरस्य दिशापरिवर्तनं दृश्यते। प्रकाशस्य एतत् विचलनं, सरलरेखीयमार्गात् विचलनम् एव अपवर्तनम् अस्ति। एतदेव अस्ति प्रकाशस्य अपवर्तनं। भवन्तः अपि सर्वे एतं प्रयोगम् अवश्यं कुर्वन्तु। धन्यवादः।